श्रीगणेशाय नमः। अथ श्री विष्णुपञ्जरस्तोत्र विनियोगः। ॐ अस्य श्री विष्णुपञ्जरस्तोत्रमन्त्रस्य नारदऋषिः अनुष्टुप् छन्दः। श्रीविष्णुः परमात्मा देवता। अहं बीजं सोऽहं शक्तिः। ॐ ह्रीं कीलकं मम सर्वदेहरक्षणार्थं पाठे विनियोगः। ध्यानं परमं परस्मात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायाम् सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहुवे वासुदेवश्च हृदि दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलम्। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशम्। श्रीवत्साङ्कश्च सर्वेषाङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनम्। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु च रणे चैव चोरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्मा विष्णु महेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानां दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलेपति। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनम्।
विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् तुलस्योवाच ॐ नमो भगवते तुभ्यं नारायण जगत्पते केवलानुभवानन्द स्वरूप परमेश्वर कंसारये महेशाय केशवाय नमोऽस्तुते हरये नरसिंहाय श्रीकान्ताय नमो नमः नमो भक्त्यैकलभ्याय तर्कदूराय ते नमः नमो वेदान्तवेद्याय विद्यावेद्याय ते नमः नमस्ते श्रुतिगम्याय श्रुतिस्तुत्याय ते नमः नमो नीलघनश्याम तनवे धृतमूर्तये बहुरूपोरुरूपाय निरूपाय नमो नमः पूजकाय च पूज्याय पत्रपुष्पफलः प्रभो अभवाय भवेच्छेत्रे सुखदुःखप्रदाय च तवैवाहं सुखकरा पञ्चमे प्रभुरीश्वर नमस्तुभ्यं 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 हरे नमः इति श्रुत्वा दण्डवत्सा कृत्वा तञ्च प्रदक्षिणम् पुनस्तुष्टावतुष्टात्मा वचोभिर्मलः सखी विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धे तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः
हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगे योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम् पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवे वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु हृषीकेशश्च नासिके नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मा विष्णुमहेश्वरः जले रक्षतु वाराह स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रो रक्षतु चन्द्रमः पन्थानां दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलेपति मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं
विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् तुलस्योवाच ॐ नमो भगवते तुभ्यं नारायण जगत्पते केवलानुभवानन्द स्वरूप परमेश्वर कंसारये महेशाय केशवाय नमोऽस्तुते हरये नरसिंहाय श्रीकान्ताय नमो नमः नमो भक्त्यैकलभ्याय तर्कदूराय ते नमः नमो वेदान्तवेद्याय विद्यावेद्याय ते नमः नमस्ते श्रुतिगम्याय श्रुतिस्तुत्याय ते नमः नमो नीलघनश्याम तनवे धृतमूर्तये बहुरूपोरुरूपाय निरूपाय नमो नमः पूजकाय च पूज्याय पत्रपुष्पफलः प्रभो अभवाय भवेच्छेत्रे सुखदुःखप्रदाय च तवैवाहं सुखकरा पञ्चमे प्रभुरीश्वर नमस्तुभ्यं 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 हरे नमः इति श्रुत्वा दण्डवत्सा कृत्वा तञ्च प्रदक्षिणम् पुनस्तुष्टावतुष्टात्मा वचोभिर्मलः सखी विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धे तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः
हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगे योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम् पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवे वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु हृषिकेशश्च नासिके नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः कपोलो केशवो रक्षेत् वैकुण्ठः सर्वतो दिशम् श्रीवत्साङ्कश्च सर्वेषा अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मा विष्णुमहेश्वरः जले रक्षतु वाराह स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रो रक्षतु चन्द्रमः पन्थानां दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलेपति मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनम्
विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् तुलस्योवाच ॐ नमो भगवते तुभ्यं नारायण जगत्पते केवलानुभवानन्द स्वरूप परमेश्वर कंसारये महेशाय केशवाय नमोऽस्तुते हरये नरसिंहाय श्रीकान्ताय नमो नमः नमो भक्त्यैकलभ्याय तर्कदूराय ते नमः नमो वेदान्तवेद्याय विद्यावेद्याय ते नमः नमस्ते श्रुतिगम्याय श्रुतिस्तुत्याय ते नमः नमो नीलघनश्याम तनवे धृतमूर्तये बहुरूपोरुरूपाय निरूपाय नमो नमः पूजकाय च पूज्याय पत्रपुष्पफलः प्रभो अभवाय भवेच्छेत्रे सुखदुःखप्रदाय च तवैवाहं सुखकरा पञ्चमे प्रभुरीश्वर नमस्तुभ्यं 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 हरे नमः इति श्रुत्वा दण्डवत्सा कृत्वा तञ्च प्रदक्षिणम् पुनस्तुष्टावतुष्टात्मा वचोभिर्मलः सखी विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धे तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः
हयग्रीवो जितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगे योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम् पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवे वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु हृषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मा विष्णुमहेश्वरः जले रक्षतु वाराह स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः पन्थानां दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलेपति मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं
विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् तुलस्योवाच ॐ नमो भगवते तुभ्यं नारायण जगत्पते केवलानुभवानन्द स्वरूप परमेश्वर कंसारये महेशाय केशवाय नमोऽस्तुते हरये नरसिंहाय श्रीकान्ताय नमो नमः नमो भक्त्यैकलभ्याय तर्कदूराय ते नमः नमो वेदान्तवेद्याय विद्यावेद्याय ते नमः नमस्ते श्रुतिगम्याय श्रुतिस्तुत्याय ते नमः नमो नीलघनश्याम तनवे धृतमूर्तये बहुरूपोरुरूपाय निरूपाय नमो नमः पूजकाय च पूज्याय पत्रपुष्पफलः प्रभो अभवाय भवेच्छेत्रे सुखदुःखप्रदाय च तवैवाहं सुखकरा पञ्चमे प्रभुरीश्वर नमस्तुभ्यं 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 हरे नमः इति श्रुत्वा दण्डवत्सा कृत्वा तञ्च प्रदक्षिणं पुनस्तुष्टावतुष्टात्मा वचोभिर्मलः सखी विष्णोर्जिष्णोर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारे रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धे तनया वल्लभस्तथा शेषशायी पन्नगारे वाहनो विष्टरस्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः
हयग्रीवोजितरिपो रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगे योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्।